श्री सूर्यस्तोत्र देवा ऊचुः नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नान्धामवते नमः। ज्ञानेकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने। वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये। इदमस्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि। न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत्। सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया। भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशो विरिदं स्पृष्टं सर्वं सञ्जायते शुचि। क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां। होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः। सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः। यतः साममयश्चैव ततो नाथ त्रयीमयः। त्वमेव ब्रह्मणो रूपं परं च परमेव च। मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः। निमेषकाष्ठादिमयः कालरूपः शयात्मकः। प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु। नमस्ते ऋक्स्वरूपाय सामरूपाय ते नमः। यजुः स्वरूपरूपाय साम्नान्धामवते नमः। ज्ञानेकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने। वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये। इदमस्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे। शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि। न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत्। सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः। सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया। भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशो विरिदं स्पृष्टं सर्वं सञ्जायते शुचि। क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां। होमदानादिको धर्मो नोपकाराय जायते। तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः। सकलानि च सामानि निपतन्ति त्वदङ्गतः। ऋङ्मयस्त्वं जगन्नाथ
त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदं स्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करेः स्पर्शात्
जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये इदमस्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशो विरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये इदमस्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं
तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचिं क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदमस्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद् भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशोभिरिदं स्पृष्टं सर्वं सञ्जायते शुचिं क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदमस्तोत्रवरं रम्यं
स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशो विरिदं स्पृष्टं सर्वं सञ्जायते शुचिं क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापी स्वरूपायात्ममूर्तये इदमस्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशो विरिदं स्पृष्टं सर्वं सञ्जायते शुचिं क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय
साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये इदमस्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशो विरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु नमस्ते ऋक्ष्वरूपाय सामरूपाय ते नमः यजुः स्वरूपरूपाय साम्नान्धामवते नमः ज्ञानेकधामभूताय निर्धूततमसे नमः शुद्धज्योतिः स्वरूपाय विशुद्धायामलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिल जगद्व्यापी स्वरूपायात्ममूर्तये इदमस्तोत्रवरं रम्यं स्तोत्रव्यं श्रद्धया नरे शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूतायां निष्ठायै ज्ञानचेतसां नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः शर्वरी हेतवे चैव संध्या ज्योत्स्नाकृते नमः त्वं सर्वमेतद्भगवन् जगद्भूतममता त्वया भ्रमत्याविद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशो विरिदं स्पृष्टं सर्वं सञ्जायते शुचि क्रियते त्वत्करेः स्पर्शात् जलादीनां पवित्रतां होमदानादिको धर्मो नोपकाराय जायते तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकला ह्येता यजुष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदङ्गतः ऋङ्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च
मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः शयात्मकः प्रसीद स्वेच्छया रूपं स्वतेच्छः समनं कुरु।